मङ्गलमिति प्रोक्तं विमानं रङ्गसन्नितं श्रीमुष्णं वेङ्कटाद्रिं च सालग्रामं च नैमिषम्। ततोत्रिं पुष्करं चैव नरनारायणाश्रमम्। अष्टौ मे मूर्तयः सन्ति स्वयं व्यक्ता महीतले। श्रीसूत उवाच श्रीरुद्रमुखनिर्णीता मुरारिगुणसत्कथा सन्तुष्टा पार्वती प्राह शङ्करं लोकशङ्करम्। श्रीपार्वती उवाच श्रीमुष्णेशस्य माहात्म्यं वराहस्य महात्मनः श्रुत्वा तृप्तिर्न मे जाता मनः कौतूहलायते। श्रोतुं तद्देव माहात्म्यं तस्माद् वर्णय मे पुनः, तस्माद् वर्णय मे पुनः। श्रीशङ्कर उवाच शृणु देवि प्रवक्ष्यामि श्रीमुष्णेशस्य वैभवम्। यस्य श्रवणमात्रेण महापापैः प्रमुच्यते। सर्वेषामेव तीर्थानां तीर्थराजोऽभिधीयते। नित्यपुष्करिणी नाम्नी श्रीमुष्णेया च वर्तते। जाताश्रमापहा पुण्या वराहश्रमवारिणा विष्णोरङ्गुष्ठसंस्पर्शात् पुण्यदा खलु जाह्नवी। विष्णोः सर्वाङ्गसम्भूता नित्यपुष्करिणी शुभा महानदी सहस्रेण नित्यदा सङ्गता शुभा। सकृत्स्नात्वा विमुक्तागः सद्यो याति हरे पदम्। तस्याग्नेयभागे तु अश्वत्थचाययोदके। स्नानं कृत्वा पिप्पलस्य कृत्वा चापि प्रदक्षिणं दृष्ट्वा सेतवराहं च मासमेकं नयेद्यदि। कालमृत्युं विनर्जित्य श्रिया परमया युतः। कालमृत्युः विनर्जित्य श्रिया परमया युतः। आदिव्याधिविनिर्मुक्तो ग्रहपीडा विवर्जितः। भुक्त्वा भोगानेन कांक्षा मोक्षमन्ते व्रजेद्ध्रुवम्। अश्वत्थमूलेऽर्कवारे नित्यपुष्करिणीतटे वराहकवचं जप्त्वा शतवारं जितेन्द्रियः। क्षयापस्मारककुष्ठाद्यैः महारोगैः प्रमुच्यते। वराहकवचं यस्तु प्रत्यहं पठये यदि। शत्रुपीडा विनिर्मुक्तो भूपतित्वमवाप्नुयात्। लिखित्वा धारयेद्यस्तु बाहुमूले गलेऽथवा। भूतप्रेतपिशाचाद्यः यक्षगन्धर्वराक्षसाः शत्रवो घोरकर्माणो ये चान्ये विषजन्तवः। नष्टदर्पा विनश्यन्ति विद्रवन्ति दिशो दश। श्रीपार्वती उवाच तद्ब्रूहि कवचं मह्यं येन गुप्तो जगत्त्रये सञ्चरते ववन्मर्त्यः सर्वशत्रुविभीषणः। येनाप्नोति च साम्राज्यं तन्मे ब्रूहि सदाशिव, तन्मे ब्रूहि सदाशिव। श्रीशङ्कर उवाच शृणु कल्याणि वक्ष्यामि वराहकवचं शुभं। येन गुप्तो लभेन्मर्त्यो विजयं सर्वसम्पदम्। अङ्गरक्षाकरं पुण्यं महापातकनाशनं सर्वरोगप्रशमनं सर्वदुर्ग्रहनाशनम्। विषाभिचारकृत्यादि शत्रुपीडा निवारणं नोक्तं कस्यापि पूर्वं हि गोप्यात् गोप्यतरं यतः। वराहेण पुरा प्रोक्तं मह्यं च परमेष्टिने युद्धेषु जयदं देवी शत्रुपीडा निवारणम्। वराहकवचात् गुप्तो नाशुभं लभते नरः। वराहकवचात् गुप्तो नाशुभं लभते नरः। वराहकवचस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः। चन्दोऽनुष्टुप्तदा देवो वराहो भूपरिग्रहः। प्रक्षाल्य पादौ पाणी च सम्यगाचम्य वारिणा। कृत्वा स्वाङ्गकरन्यासः सपवित्रबुधमुखः। ॐ भूर्भुवः सुवरति नमो भूपतियेऽपि च। नमो भगवते पश्चाद्वराहाय नमस्तथा। येषं षडङ्गं न्यासं च न्यसेदङ्गुलिषु क्रमात्। नमः श्वेतवराहाय महाकोलाय भूपते। यज्ञाङ्गाय शुभाङ्गाय सर्वज्ञाय परात्मने। स्रवतुण्डाय धीराय परब्रह्मस्वरूपिणे। वक्रदंष्ट्राय नित्याय नमो तैर्नामभिक्रमात्। अङ्गुलीषु नसेद्विद्वान् करपृष्ठतलेष्वपि ध्यात्वा श्वेतवराहं च पश्चान्मन्त्रमुदीरयेत्। ध्यानम्। ॐ श्वेतं वराहवपुषं क्षितिमुद्धरन्तं संघारि सर्ववरदाभययुक्तबाहुं। ध्याये निजैश्च तनुभिः सकलैरुपेतं पूर्णं विभुं सकलवाञ्छितसिद्धये जपम्। कवचं। वराह पूर्वतः पातु दक्षिणे दण्डकान्तकः। हिरण्याक्षहरः पातु पश्चिमे गदयायुतः। उत्तरे भूमिहृत्पातु अधस्त्वाद्वायुवाहनः। ऊर्ध्वं पातु हृषीकेशो दिग्विदिक्षु गदाधरः। प्रातः पातु प्रजानादः कल्पकृत्सङ्गमेव तु। मध्याह्ने वज्रकेशस्तु सायाह्ने सर्वपूजितः। प्रदोषे पातु पद्माक्षो रात्रौ राजीवलोचनः। निशीन्द्रगर्भः पातु पातुषाः परमेश्वरः। अटव्यामग्रजः पातु गमने गरुडासनः। स्थले पातु महातेजाः जले पात्ववनीपतिः। गृहे पातु गृहाध्यक्षः पद्मनाभः पुरोवतु। झिल्लिकावरदः पातु स्वग्रामे करुणाकरः। रणाग्रे दैत्यः पातु विषमे पातु चक्रभृतु। रोगेषु वैद्यराजस्तु कोलो व्याधिषु रक्षतु। तापत्रयात्तपोमूर्त्री कर्मपाशाच्च विश्वकृत्। क्लेशकालेषु सर्वेषु पातु पद्मापतिर्विभुः। तापत्रयात्तपोमूर्तिः कर्मपाशाच्च विश्वकृत्। क्लेशकालेषु सर्वेषु पातु पद्मापतिर्विभुः। हिरण्यगर्भसंस्तुत्यः पादौ पातु निरन्तरम्। गुल्फौ गुणाकरः पातु जङ्घे पातु जनार्दनः। जानू च जयकृत्पातु पातूरु पुरुषोत्तमः। रक्ताक्षो जघने पातु कटिं विश्वम्भरोऽवतु। पार्श्वे पातु सुराध्यक्षः पातु कुक्षिं परात्परः। नाभिं ब्रह्मपिता पातु हृदयं हृदयेश्वरः। महादंष्ट्रहस्तनौ पातु कण्ठं पातु विमुक्तिदः। प्रभञ्जनपतिर्बाहू करौ कामपितावतु। हस्तौ हंसपतिः पातु पातु सर्वाङ्गुलीर्हरिः। सर्वाङ्गश्चिबुकुं पातु पात्वोष्टौ कालनेमिह। मुखं तु मधुहा पातु दन्तान् दामोदरोऽवतु। नासिकामव्ययः पातु नेत्रे सूर्येन्दुलोचनः। पालं कर्मफलाध्यक्षः पातु कर्णौ महारथः। शेषसायी शिरः पातु केशान् पातु निरामयः। सर्वाङ्गं पातु सर्वेशः सदा पातु सतीश्वरः। इतीदं कवचं पुण्यं वराहस्य महात्मनः। यः पटे शृणुयाद्वापि तस्य मृत्युर्विनश्यति। नं नमस्यन्ति भूतानि भीताः साञ्जलिपाणयः। राजत्यस्तु भयं नास्ति राज्यं भ्रंशो न जायते। यन्नाम स्मरणाद् भीताः भूतवेतालराक्षसाः। महारोगाश्च नश्यन्ति सत्यं सत्यं वदाम्यहं। कण्ठे तु कवचं बद्ध्वा वन्ध्या पुत्रवती भवेत्। शत्रुसैन्यक्षयप्राप्तिः दुःखप्रशमनं तथा उत्पातदुर्निमित्तादि सूचितारिष्टनाशनम्। ब्रह्मविद्या प्रबोधं च लभते नात्र संशयः। धृत्वेदं कवचं पुण्यं मां धाता परवीरः। जित्वा तु शाम्बरीं मायां दैत्यान्द्रानवदीक्षणात्। कवचेनावृतो भूत्वा देवेन्द्रोऽपि सुरारिः। भूम्योपदिष्टकवच धाराणां नरकोऽपि च। सर्वावध्यो जयी भूत्वा महतीं कीर्तिमाप्तवान्। अश्वत्थमूलेऽर्कवारे नित्यपुष्करिणीतटे वराहकवचं जप्त्वा शतवारं पठेद्यदि। अपूर्वराज्यसम्प्राप्तिं नष्टस्य पुनरागमं लभते नात्र सन्देहः सत्यमेतन्मयोदितम्। जप्त्वा वराहमन्त्रं तु लक्षमेकं निरन्तरं। दशांशं तर्पणं होमं पायसेन घृतेन च। कुर्वान्त्रिकालसन्ध्यासु कवचेनावृतो यदि। भूमण्डलाधिपत्यं च लभते नात्र संशयः। इदमुक्तं मया देवी गोपनीयं दुरात्मनां। वराहकवचं पुण्यं संसारार्णवतारकम्। इदमुक्तं मया देवी गोपनीयं दुरात्मनां। वराहकवचं पुण्यं संसारार्णवतारकम्। महापातककोटिघ्नं भुक्तिमुक्तिफलप्रदं। वाच्यं पुत्राय शिष्याय सद्वृत्ताय सुधीमते। इति प्रत्युर्वचः श्रुता देवी सन्तुष्टमानसा। विनायकगुहो पुत्रौ प्रपदे द्वौ सुरार्चितौ। कवचस्य प्रभावेन लोकमाता च पार्वती। यदिदं शृणुयान्नित्यं यो वा पठति नित्यशः। कवचस्य प्रभावेन लोकमाता च पार्वती। य इदं शृणुयान्नित्यं यो वा पठति नित्यशः। समुक्तः सर्वपापेभ्यो विष्णुलोके महीयते। समुक्तः सर्वपापेभ्यो विष्णुलोके महीयते। इति श्रीवराहकवचं सम्पूर्णम्।